श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं नवमः सर्गः। स्वस्वशक्ति अनुसारेण सगर्वं भाषमाणान् निशाचरान् वारयित्वा विभीषणो नीतिपुरस्सरं वक्तुम् उपक्रमते। तच्छ्रुत्वा रावणः स्ववेश्म प्रविशति। ततो निकुम्भोरभसः सूर्यशत्रुर्महाबलः सुप्तघ्नो यज्ञकोपश्च महापार्श्वमहोदरौ अग्निकेतुश्च दुर्धर्षो रश्मिकेतुश्च राक्षसाः इन्द्रशत्रुश्च बलवांस्ततो वै रावणात्मजः प्रहस्तोत विरूपाक्षो वज्रदंश्रो महाबलः धूम्राक्षोत निकुम्भश्च दुर्मुखश्चैव राक्षसः परिघान् पट्टिशान् शूलान् प्रासान् शक्तिपरश्वघान् चापानि च सुबाणानि खड्गांश्च विपुलाम्बुभान् प्रगृह्य परमक्रुद्धा समुत्पत्य च राक्षसाः अब्रुवन् रावणं सर्वे प्रदीप्ता इव तेजसा अद्य रामं वदिष्यामः सुग्रीवं च स लक्ष्मणं कृपणं च हनुमन्तं लङ्कायेन प्रदर्शिता तान् गृहीतायुधान् सर्वान् वारयित्वा विभीषणः अब्रवीत् प्राञ्जलिर्वाक्यं पुनः प्रत्युपवेश्यताम् अप्युपायैर्स्त्रिभिस्तात योऽर्थप्राप्तुं न शक्यते तस्य विक्रमकालांस्तान्युक्तानाहुर्मनीषिणः प्रमत्तेष्वभियुक्तेषु वैदेन प्रहतेषु च विक्रमास्तात् सिद्ध्यन्ति परीक्ष विधिना कृताः अप्रमत्तं कथं तं तु विजिगीषुं बले स्थितं जिगरोषं दुरादर्शं तं दर्शयितुमिच्छत समुद्रं लङ्घयित्वा तु घोरं नदनदीपतिं गतिं हनुमतो लोके को विद्यातर्कयेतवा बलान्यपरिमेयानि वीर्याणि च निशाचराः परेषां सहसा वज्ञा न कर्तव्या कथञ्चन किं च राक्षसराजस्य रामेणापकृतं पुरा आजहार जनस्थानामस्य भार्यां यशस्विनः खरो यद्यतिष्ठत्तस्तु सरामेण हतोरणे अवश्यं प्राणिना प्राणा रक्षितव्या यथा बलम् अयशस्त्यं अनायुष्यं परदाराभिमर्शनम् अर्थक्षयकरं घोरं पापस्य च पुनर्भवम् एतन्निमित्तं वैदेही भयं नः सुमहत् भवेत् आहृता सा परित्याज्या कलहार्थे कृतेनु किं न तु क्षमं वीर्यवता तेन धर्मानुवर्तिना वैरं निरर्थकं कर्तुं दीयतामस्य मैथिली यावन्न सहजं साश्वं बहुरत्नसमाकुलां पुरीं धारयते बाणैर्दीयतामस्य मैथिली यावत् सुघोरा महती दुर्दर्शा हरिवाहिनी नावस्कन्दति नो लङ्कां तावत् सीता प्रदीयतां विनश्योद्धि पुरी लङ्का शूरा सर्वे च राक्षसाः रामस्य दयिता पत्नी न स्वयं यदि दीयते प्रसादये त्वां बन्धुत्वात् कुरुष्व वचनं मम हितं तथ्यं त्वहं ब्रूमि दीयतामस्य मैथिली पुरा शरत् सूर्यमरीचित् सन्निभान् नवाग्रपुङ्गान् सुदृढान् नृपात्मजः सुजत्
त्यमोगान विशिकान वधाय ते प्रदीयतां दाशरथाय मैथिली त्यजाशुकोपं सुखधर्मनाशनं भजस्व धर्मं रतिकीर्तिवर्धनं प्रसीद जीवेम समुद्र बांधवाः प्रदीयतां दाशरथाय मैथिली विभीषणवच श्रुत्वा रावणो राक्षसेश्वरः विसर्जयित्वा तान् सर्वान् प्रविवेश स्वकं गृहम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे नवमः सर्गः।